श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 270तमः सर्गः। अतिकायं हतं श्रुत्वा लक्ष्मणेन महोजसा उद्वेगम् अगमद्राजा वचनं चेदमब्रवीत्। धूम्राक्षः परमामर्षि धन्वी शस्त्रभृतां वरः अकम्पनः प्रहस्तश्च कुम्भकर्णस्तथैव च एते महाबला वीराः राक्षसा युद्धकाङ्क्षिणः जेतारः परसैन्यानां परैर्नित्यापराजिताः निहतास्ते महावीराः रामेणाक्लिष्टकर्मणा राक्षसाः सुमहाकायाः नानाशस्त्रविशारदाः अन्ये च बहवः शूराः महात्मानो निपातिताः। प्रख्यातबलवीर्येण पुत्रेणेन्द्रजिता मम यौहितौ भ्रातरौ वीरौ बद्धौ दत्तवरैः शरैः। यन्न शक्यं सुरैः सर्वैः असुरैर्वा महाबलैः मोक्तुं तद्बन्धनं घोरं यक्षगन्धर्वकिन्नरैः तन्न जाने प्रभावैर्वा मायया मोहनेन वा शरबन्धाद्विमुक्तौ तौ भ्रातरौ रामलक्ष्मणौ। ये योधाः निर्गताः शूराः राक्षसा मम शासनात् ते सर्वे निहता युद्धे वानरैः सुमहाबलैः। तं न पश्याम्यहं युद्धे योऽद्य रामं सलक्ष्मणं शासयेत् सबलं वीरं ससुग्रीवविभीषणम्। अहोऽनुबलवान् रामः महदस्त्रबलं च वै यस्य विक्रममासाद्य राक्षसा निधनं गताः। तं मन्ये राघवं वीरं नारायणमनामयं तद्भयाद्धिपुरी लङ्का पिहितद्वारतोरणा। अप्रमत्तैश्च सर्वत्र गुप्तैः रक्ष्या पुरी त्वियम्। अशोकवनिकायाञ्च यत्र सीताभिरक्ष्यते निष्क्रामो वा प्रवेशो वा ज्ञातव्यः सर्वथैव नः। यत्र यत्र भवेद्गुल्मः तत्र तत्र पुनः पुनः सर्वतश्चापि तिष्ठध्वं स्वैः स्वैः परिवृता बलैः। द्रष्टव्यं च पदं तेषां वानराणां निशाचराः प्रदोषे वार्धरात्रे वा प्रत्यूषे वापि सर्वतः। नावज्ञातेषु कर्तव्या वानरेषु कदाचन द्विषतां बलमुद्युक्तम् आपतत् किं स्थितं सदा। ततस्ते राक्षसाः सर्वे श्रुत्वा लङ्काधिपस्य तत् वचनं सर्वमातिष्ठन् यथावत्तु महाबलाः। स तान् सर्वान् समादिश्य
रावणो राक्षसाधिपः मन्युशिल्यं वहन् दीनः प्रविवेश स्वमालयम् ततः स सन्दीपितकोपवह्निः निशाचराणाम् अधिपो महाबलः तदेव पुत्रव्यसनं विचिन्तयन् मुहुर्मुहुश्चैव तदा व्यनिश्वसत् इति आर्षे श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 270तमः सर्गः।